क्वचिदथ तपनोपरागकाले पुरीनिदधत्कृतवर्म कामसूनु यदुकुलमहिलावृतः सुतीर्थं समुपगतोऽसि समन्तपञ्चकाख्यम्। बहुतरजनताहिताय तत्र त्वमपि पुनन्विनिमज्यतीर्थतोऽयं द्विजगणपरिमुक्तवित्तराशिः सममिलथा कुरु पाण्डवादिमित्रैः। तव खलु दयिता जनैः समेता द्रुपदसुता त्वयि गाढभक्तिभारा तदुदित भवदाहृतिप्रकारैः अतिमुमुदे सममन्यभामिनीभिः। तदनु च भगवन्निरीक्ष्य गोपान् अतिकुतुकादुपगम्यमानयित्वा चिरतरविरहातुराङ्गरेखाः पशुपवधो सरसं त्वमन्वयासि। सपदि च भवदीक्षणोत्सवेन प्रमुषितमानहृदं नितम्बिनीनाम् अतिरसपरिमुक्तकञ्चुलीके परिचयहृद्यतरे कुचेऽन्यरैषीः। रिपुजनकलहै पुनः पुनर्मे समुपगतैर्यति विलम्बनाभूत् इति कृतपरिरम्भणे त्वयिद्राक् अतिविवशा खलु राधिका निरील्ये। अपगतविरहव्यथास्तदाताः रहस्यविधाय तदाथ तत्त्वबोधम् परमसुखचिदात्मकोऽहमात्मेति उदयतु वः स्फुटमेव चेतसीति। सुखरसपरिमिश्रितो वियोगः किमपि पुरा भवदुद्धवोपदेशैः समभवदमुतः परं तु तासां परमसुखैक्यमयी भवद्विचिन्ता। मुनिवरनिवहैस्तवाथ पित्रा दुरितशमायशुभानि पृच्छ्यमाणैः त्वयि सति किमिदं शुभान्तरैरिति उरुहसितैरपि याजितस्तदासौ। सुमहति यजने वितायमाने प्रमुदितमित्रजने सहैव गोपाः यलुजनमहितास्त्रिमासमात्रं भवदनुसङ्गरसं पुरेव भेजुः। व्यपगमसमये समेत्य राधां दृढमुपगुह्य निरीक्ष्य वेतखेदां प्रमुदितहृदयः पुरं प्रयातः पवनपुरेश्वर पाहि मां गदेभ्यः।